निष्पत्ति शब्दार्थम चाश्रित्य रसस्वरूप निरूपकाणाम आलंकारिकाणाम महान कलकलः वर्तते। अनेकानि मतानि सन्ति। तत्र चत्वारि मतानि प्रसिद्धानि सन्ति। भट्टलोल्लटादीनां मतं, श्रीशङ्कुकस्य मतं, भट्टनायकस्य मतं, अभिनवगुप्तस्य च मतं। अभिनवगुप्तमतस्य आश्रयणं मम्मटेन कृतम् इति प्रागेव अभिहितम्। अन्ये त्रयः व्याख्यातारः के सन्ति। किंच अभिनवगुप्तस्य मतं किं वर्तते यदाश्रित्य मया रसस्वरूपं निरूपितम् एतद् दर्शयितुं काव्यप्रकाशे अग्रिमः ग्रन्थः वर्तते। अतः अस्ति एतद् विवृण्वते। एतदिति पदेन भरतस्य रससूत्रं ग्राह्यम्। तो एतत् सूत्रं विवृण्वते व्याख्यान्ति इत्यर्थः अस्ति। विवृण्वते इत्यस्य संबंधः भट्टलोल्लट प्रभृतयः इति अग्रिमेन पदेन अस्ति। भट्टलोल्लट प्रभृतयः एतत् सूत्रं व्याख्यान्ति विवृण्वते। तत्र भट्टलोल्लटस्य व्याख्यानं किं वर्तते। तन्मते रसपदार्थः कः वर्तते, रसस्वरूपं किं भवति इति प्रतिपाद्यते। विभावैर्ललनोद्यानादिभिः इत्यारभ्य प्रतीयमानो रसः इति ग्रन्थं यावत्। अत्र यद् बृहद् वाक्यं वर्तते तत्र वाक्ये रसपदम् अत्र लक्ष्यं बोधयति। रसः लक्ष्यत्वेन अभिमतः वर्तते, अर्थात रसः उच्यते, रस संज्ञा अस्ति। तर्हि कस्य रस संज्ञा अस्ति, कः रसः उच्यते इति शंकायाम् अत्र वर्तते यत् स्थायी भावः, स्थायी भावः एव रसः उच्यते। स्थायी भावः कीदृशः भवति। कीदृशः सन् स्थायी भावः रसः उच्यते। तर्हि भट्टलोल्लटः व्याख्याति जनितः इति। यह स्थायी भावः जनितः भवति
उत्पन्नः भवति उत्पादितः भवति स स्थायी भावः रसः उच्यते। तर्हि केन जनितः भवति? रत्यादिकः यः भावः, यः भावः रस उच्यते, स केन जनितः भवति? तर्हि उच्यते विभावैः। रससूत्रे स्थितं यत् वर्तते विभावपदं, तस्य व्याख्यानं भट्टलोल्लटेन क्रियते। यदत्र विभावपदस्य अर्थः वर्तते कारणम्, तत्कारणेन जनितः। कारणेन जनितः स्थायी भावः रसः उच्यते। तो विभावैः अग्रे संबंधः अस्ति कारणैः। ललनोद्यानादिभिः आलम्बनोद्दीपन कारणैः। आलम्बन रूपाणि उद्दीपन रूपाणि च यानि कारणानि भवन्ति, तैः रत्यादिकः भावः जनितः भवति, उत्पन्नः भवति। तर्हि आलम्बन कारणानि कानि सन्ति? उद्दीपन कारणानि कानि सन्ति? तर्हि उच्यते ललनोद्यानादिभिः। ललना नायिका, उद्यानं च आदिनी येषां तैः आलम्बनोद्दीपन कारणैः। तत्र ललना या भवति नायिका, सा आलम्बन कारणम उच्यते। आलम्बन विभावः कथ्यते। अतः नायिकां दृष्ट्वा कस्मिंश्चित् नायके रतिभावः उत्पन्नः भवति। अतः ललना आलम्बन कारणम् उच्यते। रत्यादिकः भावः वस्तुतः संस्कार रूपेण अंतःकरणे तिष्ठति। ललना नायिका तस्य उद्बोधं करोति। उद्बुद्धा भवति रतिः। एवं रतेः उद्बोध कारणं वर्तते ललना। एवं उद्बोधं प्राप्ता या वर्तते रतिः, या वासना रूपेण पूर्वं स्थिता आसीत्, तस्याः उद्दीप्तिः यैः क्रियते तानि कारणानि, उद्दीप्तेः कारणानि, उद्दीपन कारणानि, उद्दीपन विभावाः वा उच्यन्ते। तत्र
कानि तानि कारणानि सन्ति तर्हि उक्तं यत् आलम्बनं यत् वर्तते नायिका तस्याः ये गुणाः सन्ति सौन्दर्यादयः सद्गुणादयः ते अपि वासनायाः रत्यादिरूपायाः वासनायाः उद्दीप्तिं कुर्वन्ति। अतः आलम्बनस्य गुणाः अपि उद्दीपन कारणानि उच्यन्ते। एवं कानिचित् तटस्थानि उद्दीपनानि भवन्ति यथा वसन्तादि कालः वाटिकादि रूपः देशः एभिः देश कालादिभिः रतिः पुनः पुनः स्मार्यते। अतः उद्दीपन कारणैः वासनायाः पुनः पुनः स्मारणं यत् वर्तते तदेव उद्दीप्तिः उच्यते रत्यादीनां। तथैव उक्तं वर्तते सैव हि वासनायाः रतेः उद्दीप्तिः यत् स्मरण परिणामः दृढ़ीभावः। एवं नायिका गुणाः देशकालादयः ये उद्दीपकाः सन्ति ते अत्र उद्यान शब्देन विवक्षिताः सन्ति। एवं आलम्बनस्य गुणाः अपि तत्र आदि शब्देन विवक्षिताः सन्ति। ललनापदेन तु आलम्बन कारणम् अत्र विवक्षितं वर्तते। इत्थं संस्कार रूपेण स्थिता रतिः या वर्तते तस्याः रतेः उद्बोधः यः वर्तते स एव अत्र जननम् अस्ति। रतेः स्मृतेः जननम्। एवं विभाव पदस्य अर्थः अस्ति ललनोद्यानादि रूपम आलम्बनोद्दीपन कारणम। तो आलम्बनोद्दीपनादि भी कारणैः रत्यादिकः भावः यः वर्तते स जनितः भवति, अर्थात उद्बोधितः भवति, स्मारितः भवति, उद्बोधं प्रापितः भवति। स्मरण द्वारा रत्यादीनाम् अत्र जनकत्वम् उक्तम्। वासना रूपेण तु पूर्वतः एव रत्यादयः भावाः सिद्धाः सन्ति। अतः ललनोद्यानादिभिः आलम्बनोद्दीपन कारणैः यः रत्यादिको भावः जनितः स रसः उच्यते इति खण्डशः एकं वाक्यं सम्पद्यते। पुनश्च रससूत्रे
अनुभाव पदम प्रयुक्तम तस्य अर्थम विवृणुते भट्टलोल्लटः कटाक्ष भुजा क्षेप प्रभृतिभिः कार्यैः प्रतीति योग्यः कृतः। यह रत्यादिकः भावः विभावैः जनितः स एव भावः प्रतीतेः योग्यतां विषयतां नीतः भवति प्रतीति विषयीकृतः। तर्हि कैः प्रतीति विषयतां प्राप्तः भवति स रत्यादिकः भावः तर्हि उच्यते अनुभावैः। ते अनुभावाः भवन्ति कटाक्ष भुजाक्षेप प्रभृतयः। ये कार्यरूपा भवन्ति। उद्बुद्धा रतिः स्वाभीष्टं प्राप्तुम् अनेकानि कार्याणि जनयति किंच उद्बुद्धा सा रतिः मनसि शरीरे च कामपि विकृतिं जनयति। अतः रतिजन्याः कटाक्षादयः सन्ति। भुजाक्षेपः भुजम उत्थाप्य अभीष्टां नायिकां आह्वातुं प्रयत्नः वर्तते। भुजम उत्थाप्य काचित् आहूयते कश्चित् आहूयते इति प्रसिद्धं वर्तते। तर्हि कटाक्ष भुजाक्षेप प्रभृतिभिः कार्यैः प्रतीति योग्यः कृतः स भवति रत्यादि भावः। अयं रतिमान् भुजाक्षेप कटाक्षादि मत्वात् एवं एतैः कटाक्षादिभिः सह स्थायी भावस्य संबंधः वर्तते गम्यगमक भावः। एवं गम्यगमक भावः यः अस्ति तत्र मूलं वर्तते जन्यजनक भावः। यथा बह्निना जन्यः धूमः बह्निं ज्ञापयति दृष्टः सन् तथैव स्थायी भावेन जन्याः ये एते कटाक्षादयः सन्ति तेषां कटाक्षादीनां ज्ञानेन कटाक्षादीनाम् अधिकरणे अयं रतिमान् इत्याकारकं ज्ञानं भवति। अत्र प्रतीति शब्दस्य अर्थः अनुमितिः इत्यपि कृतः वर्तते। तत्र कटाक्षादीनां व्यभिचारित्वेन
न्यायादि प्रसिद्धा तु अनुमिति ही नास्ति अपितु अनुमित्या भाषा भवितुम अर्हति। अतः प्रतीति ही ज्ञानम भवति इति सामान्येन मम्मटेन उक्तम। तो प्रतीति विषयताम प्राप्तः भवति स कटाक्षादिभिः रत्यादिकः भावः। इत्थं विभावस्य रत्यादिभिः सह स्मरणद्वारा जन्यजनक भावः अस्ति। कार्यकारण भावः अस्ति। कटाक्षादिभिः सह जन्यजनक भाव मूलकः गम्यगमक भावः ज्ञाप्य ज्ञापक भावः अत्र संबंधः वर्तते। इत्थं द्वितीयं वाक्यं भवति अनुभावैः ये अनुभवन्ति रत्यादेः उद्बोधम् अनु रत्यादेः उद्बोधात् पश्चात् एते भवन्ति। किंच उद्बुद्धम रत्यादिम एते अनुभावयन्ति अनुभव गोचरतां नयन्ति। अतः अनुभाव शब्देन उक्ताः। ललनादयः वासनारूपेण स्थितं रत्यादिकं भावं ज्ञापयन्ति स्मृतिगोचरतां नयन्ति। अतः ते विभावपदेन विभावयन्ति इति व्युत्पत्त्या विभावपदेन ते अभिहिताः। इत्थम् अनुभावैः प्रतीतियोग्यः कृतः रत्यादिकः भावः रसः उच्यते इति द्वितीयं वाक्यं। तत्र भवति। अग्रे पुनः उच्यते उपचितः रत्यादिकः भावः। यह रत्यादिकः भावः उपचितः भवति स रसः उच्यते। तर्हि कैः उपचितः भवति? तब व्यभिचारिभिः। व्यभिचारी पदस्य व्याख्यानं क्रियते सहकारिभिः निर्वेदादिभिः। तो निर्वेदादिभिः सहकारिभिः स्थायी भावः उपचयं प्राप्नोति। अत्र व्यभिचारिभिः स्थायिनः कीदृशः उपचयः कीदृशी वृद्धिः भवति इति विचारणीयः भवति। तत्र क्रमः वर्तते उत्पन्ना रतिः संगमस्य अभिलाषम् उत्पादयति। संगमस्य उपायः कथं भवेत्? उपायस्य चिन्तां जनयति। यदि संगमस्य उपायः न लभ्यते
तदा विषादं जनयति। पुनः विचार्यते यत् कुञ्जाभिसरणादेः कि कुञ्जे गन्तव्यम्, एकान्तस्थाने गन्तव्यम्, तत्र संगमः संभवति। एवं मतिः एवं रत्यादिकेन भावेन तत्र संगमाभिलाषादि जननद्वारा तत्र व्यभिचारिणः जन्यन्ते। एवं जनिताः ते व्यभिचारिणः जनिताः ये व्यभिचारिणः भवन्ति तैः सह कृतः रत्यादि स्थायी भावः अधिकं स्मार्यते। एवं अधिकं स्मार्यमाणः स रत्यादि भावः अधिकान् अनुभवान् जनयति। एवं निर्वेदादिभिः व्यभिचारिभिः रतेः पुनः पुनः स्मारणम् एव उपचयः वर्तते। समानाकाराया संवित्तिः भवति, रतेः पुनः पुनः स्मृतिरूपाया संवित्तिः भवति, ज्ञानं भवति। तस्याः पुनः पुनः जननम् एव अत्र उपचयः इति विवरण टीकादौ लिखितम् अस्ति। उपचित इति स्मारकत्व संबंधेन उपयुज्यते। उपचयस्तु कार्ये जननीये व्यापार संपत्तिः। अर्थात निर्वेदादिभिः सहकृतः स्थायी भावः कटाक्षादि व्यापाराणाम् अतिशयस्य जनने समर्थः भवति। निर्वेदादि सहकृते रत्यादि भावे अधिकानुभाव जनकत्वं भवति। एतादृशः अधिकानुभाव जनन सामर्थ्यम एव रत्यादौ उपचयः अस्ति इति विवरण टीकाकारस्य अभिमतं वर्तते। इत्थं सहकारिभिः उपचितः अधिकानुभाव जनने समर्थीकृतः यह वर्तते रत्यादि कः भावः स रस उच्यते। तर्हि ललनादिभिः कारणैः जनितः उद्बुद्धः कटाक्षादिभिः प्रतीति विषयतां नीतः व्यभिचारिभिः निर्वेदादिभिः उपचयं प्राप्तः अधिकानुभाव जनने समर्थीकृतः यह रत्यादिकः भावः अस्ति स एव रसः वर्तते। पुनः रत्यादिकः भावः यः अयम् अस्ति
स कुत्र प्रतीयते तर्हि उच्यते प्रतीयमानः। प्रतीति विषयतां प्राप्तः। तो कैः प्रतीयमानः तर्हि सहृदयैः इति अत्र ग्राह्यम्। सहृदयाः हि काव्यं पठन्ति नाटकं च पश्यन्ति। तो सहृदयैः स प्रतीयमानः भवति। कुत्र प्रतीयमानः भवति? यथा धूमेन पर्वत रूपे अधिकरणे वह्निः प्रतीयमानः भवति, तथैव अत्र सहृदयैः यः एतादृशः स्थायी भावः स कुत्र प्रतीयमानः भवति इति शंकायाम् उच्यते रामादौ। तत्र यदि काव्यं पठ्यते सहृदयैः तदा काव्ये रामादयः शब्दाः भवन्ति, दुष्यन्तादयः शब्दाः भवन्ति। अतः रामादयः शब्दाः मुख्यया वृत्त्या यभिधा वृत्त्या रामादौ एव रत्यादिकं भावम् उपस्थापयन्ति। रामादिः सीतादि विषयक रतिमान् इत्याकारकं ज्ञानं सहृदयेषु जायते। एतादृशस्य ज्ञानस्य एतादृशः प्रतीतेः गोचरः रामादिगतः यः वर्तते रत्यादि भावः। यः रत्यादि भावः सीतादिभिः जनितः कटाक्षादिभिः अनुभव गोचरतां नीतः व्यभिचारिभिः उपचितश्च वर्तते, स एव रसमुच्यते। अतः अत्र ग्रन्थः एवं योजनीयः, मुख्यया वृत्त्या रामादौ प्रतीयमानः। अत्र काव्यगताः ये शब्दाः भवन्ति ते शब्दाः अभिधया रामादौ एव रतिं बोधयन्ति। अतः मुख्यया वृत्त्या रामादौ प्रतीयमानः इति उक्तम्। यदि तु एते रत्यादयः रामादौ अभिनयेन उपस्थाप्यन्ते, पूर्वम् उक्तं यत् तानि चेन्नाट्यकाव्ययोः, तर्हि नाट्यशब्देन तत्र अभिनयः ग्राह्यः। तो अभिनय रूपेण प्रमाणेन यदि उपस्थाप्यन्ते तदा तद्विषये कथयति अग्रे अनुकार्ये अनुकरण योग्यः यदि रामादि भवति तर्हि अनुकार्ये अनुकरण योग्ये रामादौ यः वर्तते रत्यादि भावः स अभिनयेन नर्तकेऽपि प्रतीयमानः भवति।
तो नर्तके कथम प्रतीयते तर्हि तदरूप संधानात् नर्तकः तस्य रामादेः रूपम संधत्ते रूपम धारयति रामादीनां वेशभूषादिकं धारयति एवं च रामादीनां या वचनादि रूपाः चेष्टाः सन्ति तेषामपि अभिनयः प्रदर्शयति। अतः अभिनय रूप प्रमाणेन नट रूपेपि रामे एते भावाः प्रतीयन्ते रत्यादिकः भावः नर्तकेपि प्रतीयमानः भवति। यद्यपि नर्तके स रत्यादि भावः नास्ति किंतु असन्नेव रत्यादि रूपः भावः तद्रूपतानुसंधानवशात् तस्य नटत्वे आच्छन्ने सति असंतोपि रत्यादयः भावाः तत्र प्रतीयन्ते। यथा रज्जौ असतोपि सर्पस्य ज्ञानेन भयम् उदेति, सुप्तौ असतोपि रजतस्य ज्ञानेन सुखम आनंदः उत्पद्यते, तथैव सहृदयेपि आनंदः उत्पद्यते। अतः अपि शब्देन नर्तकेपि प्रतीयते एवं रामादौ अपि प्रतीयते। रामादौ अनुकार्यत्वं तत्र नाटके एव भवति, दृश्य काव्ये एव भवति। तर्हि अनुकार्ये इति विच्छिद्य व्याख्यातं वर्तते। तो नाट्याभिप्रायेण अनुकार्ये रामादौ इति उक्तं, केवल काव्याभिप्रायेण रामादौ इति व्याख्यानं वर्तते। तर्हि भट्टलोल्लटस्य मते रसः कः पदार्थः तर्हि वक्तुं शक्यते नायिकादिरूप कारणेन जनितः कटाक्षादिरूपेण कार्येण प्रतीतिगोचरतां नीतः व्यभिचारिभिश्च निर्वेदादिभिः उपचितः उपचयं प्राप्तः पुनः पुनः स्मृति विषयतां प्रापितः यभिधया वृत्त्या रामादौ प्रतीयमानः तद्रूपसंधानवशात् अभिनयवशात् नर्तकेऽपि च प्रतीयमानः सहृदयैः प्रतीयमानः रत्यादिकः भावः रस उच्यते। एवं स्थायी भावेन सह विभावस्य जन्यजनक भावः
अनुभावस्य जन्यजनक भाव मूलः गम्यगमक भावः व्यभिचारिणश्च पोष्य पोषक भावः उपचायोपचायक भावः इति वक्तुं शक्यते। निष्पत्तिः इति शब्दस्य अर्थः उत्पत्तिः इति उत्पत्तिवाद पदेनापि इदं मतम् उच्यते। एवं यह काव्य प्रकाशस्य ग्रंथः वर्तते तदनुसारेण प्रतीयते यत् भट्टलोल्लटमते विभावपदस्य अर्थः कारणम् अस्ति, अनुभावपदस्य अर्थः कार्यं वर्तते, एवं व्यभिचारी पदस्य अर्थः सहकारी वर्तते। एते कारणादयः लोके भवन्ति, अतः वास्तव रामादौ एभिः कारणादिभिः जनितः यः विभावेन जनितः अनुभावेन प्रतीति विषयतां नीतः सहकारिभिः उपचितः यः रामादौ रत्यादि प्रतीयते स लौकिकः अस्ति, किन्तु नटे स यः प्रतीयमानः वर्तते सहृदयैः नटे प्रतीयते सः, अतः स अलौकिकः अस्ति। किन्तु रामादेः एव रत्यादिः यत्र रसशब्देन उक्तः इति स्वीकृत्य पश्चात्तनाः आलंकारिकाः अत्र अरुचिं धृतवन्तः। यदिह लौकिकः वर्तते रसस्तु लोकोत्तरः भवति, तत्र अन्यनिष्ठस्य रत्यादेः आस्वादे विघ्नः अपि भवति, एवं स परिमितः भवति, रामादिना एव संबद्धः भवति रत्यादिका भावः। रसस्तु साधारणीकृतः स्थायी भावः भवति, अतः अनुकार्यगतः रत्यादिः रसः नास्ति इति अत्र अरुचिं प्रदर्शितवन्तः। अन्यनिष्ठस्य रत्यादेः आस्वाद्यत्वं न भवति, यथा अन्यगतं धनम् आस्वाद्यं न भवति, आनंदजनकं न भवति। अतः साहित्य दर्पणे उक्तं वर्तते पारिमित्यात् लौकिकत्वात् शान्तरायतया तथा अनुकार्यस्य रत्यादिः न रसो भवेत् इति उक्तं वर्तते। इत्थं विभावादि पदानां कारणादि रूपः अर्थः कृतः वर्तते, किन्तु विवरण टीकाकारः वदति यत् काव्य प्रकाशे विभावैः इत्यस्य विवरणं यत् आलम्बनोद्दीपन कारणं वर्तते त एतत् पूर्णं विवरणं नास्ति। यतो हि भट्टलोल्लटोऽपि जानाति यत्
यह स्थायी भावः सहृदये आस्वाद्यते स वस्तुतः पूर्णरूपेण लौकिकः नास्ति। तर्हि विभावपदस्य कारण इत्यनेन किं विवरणम् अस्ति? तर्हि तत्र प्रतिपादितम् अस्ति कि पूर्वम् उक्तम् यत् यत्र रत्यादेः उद्बोधस्य कारणत्वं भवति काव्यनाट्योपस्थाप्यत्वं च भवति स एव नायिकादिः विभाव शब्देन वक्तुं शक्यते। एवं विभावपदं यद् वर्तते तस्य यः अर्थः वर्तते नायकादिः तत्र द्वौ अंशौ स्तः। एकं लौकिकं कारणत्वं वर्तते, पुनश्च काव्यनाट्योपस्थाप्यत्वं वर्तते, काव्यनाट्यगोचरत्वम् अपि वर्तते। तत्र लौकिकं यत् कारणत्वं वर्तते तदेव अत्र विवृतं वर्तते। काव्यनाट्यारोहः यः वर्तते कारणस्य एवं कार्यस्य सहकारिणश्च स च विवृतः नास्ति, अकथितः अपि स प्रतीयते। यतो हि सहृदयाः यदा काव्यं पठन्ति, नाट्यं पश्यन्ति, तदा तत्र पूर्वं यः सहृदयेषु वर्तते रत्यादेः संस्कारः, स संस्कारः यदा उद्बुद्धः भवति तदैव स रसरूपताम् आदधाति। अतः पूर्वं तेषु संस्कारः भवति यत् नायिकादिः रतेः कारणम्। इत्थं काव्ये शब्देन नाट्ये अभिनयेन च एतादृशः यः संस्कारः वर्तते सहृदयेषु, रतिः या भवति तस्याः कारणं भवति नायिकादिः, रतिः या भवति तस्याः कार्यं भवति कटाक्षादिः। एवं रतेः ये सहकारिणः भवन्ति ते निर्वेदादयः भवन्ति, लज्जादयः भवन्ति। एतादृश ज्ञानजन्यः लोके यः संस्कारः वर्तते स संस्कारः काव्यपठनेन नाट्यदर्शनेन तदानीम् उद्बुद्धः भवति। एवं प्रतिभा विषयः लौकिक ज्ञान विषयः यः एष वर्तते कार्यकारण भावः स तदानीं स्मर्यते। एवं विभाव पदार्थ गतः अर्थात विभाव पदार्थस्य यः वर्तते कारणत्व रूपः अंशः, अनुभाव पदार्थस्य यः वर्तते कार्यत्व रूपः अंशः, एवं व्यभिचारी पदस्य यः सहकारित्व रूपः अंशः वर्तते स एव
अत्र मम्मटेन विवृतः अस्ति। अतः एतत् न मन्तव्यं यत् विभावपदस्य अर्थः कारणम् एव वर्तते, अनुभावपदस्य कार्यमेव अर्थः वर्तते, एवं च व्यभिचारी पदस्य सहकारी एव अर्थः वर्तते भट्टलोल्लटस्य मते। भट्टलोल्लट मते विभावादि पदम कारणादेः एव बोधकम् इति तात्पर्यम् अत्र नास्ति, अपितु भट्टलोल्लटादिभिः विभाव पदार्थस्य कारणत्वादि रूपः यः अंशः स एव अत्र विवृतः वर्तते। यतो हि कारणत्वादि ज्ञानं विना सहृदयेष्वपि रतेः स्मरणं न भवति, स्मरणं न संभवति। इत्थं विभावादिभिः जनितं यत् वर्तते ज्ञानं, रामः सीता विषयकर्तिमान् इत्याकारकं ज्ञानम् इत्याकारकः काव्यजन्यः अभिनयजन्यश्च यः वर्तते बोधः, तस्य विषयः रत्यादिकः यः भावः वर्तते स एव रसपदेन वक्तुं शक्यते भट्टलोल्लटमते।